Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः डॉक्टर गणेश हेगडे। अथ वार्ताः। पश्चिमबंगालराज्ये विधानसभा निर्वाचनस्य प्रथमचरणस्य मतदानम् अद्य प्रातः 7:00 आरभ्य सायं 6:00 निरन्तरया प्रचलति। अस्मिन् चरणे 16 मण्डलेषु विस्तृतानि आहत्य 52,100 निर्वाचनक्षेत्राणि निर्वाचनार्थं सिद्धानि सन्ति। एषु मण्डलेषु दार्जिलिंग, कालिम्पोंग, जलपैगुरी, अलीपुरद्वार, कूचबिहार, उत्तर तथा दक्षिण दिनाजपुर, मालदा, मुर्शिदाबाद, वीरभूम, पश्चिम बर्धमान, पुरुलिया, बांकुरा, झारग्राम, पश्चिम मेदिनीपुर, पूर्व मेदिनीपुर च अन्तर्भवन्ति। अस्मिन् निर्वाचनाङ्गणे 8,70,1400 प्रत्याशिनः स्वभाग्यस्य परीक्षां कुर्वन्ति। 52,100 निर्वाचनक्षेत्रेषु 44,000 मतदानकक्षाः स्थापिताः सन्ति। एतेषु 84,370 मतदानकक्षाः अतिसंवेदनशीलाः इति ध्वजाङ्किताः सन्ति। अस्मिन् चरणे प्रायः 3.6 कोटि मतदातारः स्वस्य मताधिकारस्य प्रयोगं कुर्युः इत्यपेक्षा वर्तते। कांग्रेस अध्यक्षेण मल्लिकार्जुन खर्गे इत्यनेन प्रधानमन्त्री नरेन्द्र मोदी विरुद्धम् अपमानजनक टिप्पणीनां प्रयोगाय आदर्श आचारसंहितानां प्रावधानानाम् उल्लङ्घनस्य कारणं दर्शयितुं निर्वाचन आयोगेन कांग्रेसदलाय सूचना प्रदत्ता। एताः टिप्पण्यः खर्गेवर्येण चेन्नईनगरे पत्रकारसम्मेलने कृताः आसन्। अस्मिन् विषये भाजपा वरिष्ठनेता केन्द्रीय मन्त्री किरेन रिजिजुः दलस्य अन्ये च नेतारः निर्वाचन आयोगं प्रति स्वप्रतिवेदनां समर्पितवन्तः आसन्। रक्षामन्त्री राजनाथ सिंहः ह्यः जर्मन्यां TKMS सबमरीन् संयन्त्रघटकस्य भ्रमणं कृतवान्। सामाजिक माध्यम सन्देशे श्रीसिंहः उक्तवान् यत् तेन सह जर्मनी देशस्य रक्षामन्त्री बोरिस पिस्टोरियन् च आसीत्। मन्त्री अवोचत् यत् अस्मिन्नवसरे अत्याधुनिक प्रौद्योगिकीः, उन्नत नौसेना क्षमता च प्रदर्शिताः, याः च समुद्रीय क्षेत्रे सहकार्यस्य परस्परं लाभप्रदाः भविष्यन्ति। उत्तराखण्ड राज्यस्य चमोली मण्डले स्थितस्य बद्रीनाथधाम्नः द्वारम् अद्य प्रातः 6:15 भक्तानां कृते उद्घाटितं जातम्। भक्तानां सुरक्षित तीर्थयात्रां सुनिश्चेतुं मण्डल प्रशासनेन विस्तृत व्यवस्था कृता वर्तते। केदारनाथधाम्नः द्वारं ह्यः एव भक्तानां कृते उद्घाटितं। गंगोत्री यमुनेत्री धाम्नोः तीर्थयात्रा सुचारुतया प्रचलति। दिल्ल्याः ईन्धनस्थानकेषु वैध नियन्त्रणाधीन प्रदूषण प्रमाणपत्रं विना यानानां कृते पेट्रोल, डीजल, CNG वा PNG, LPG इत्यादीनि ईन्धनानि नैव प्राप्यन्ते। राष्ट्रिय राजधान्यां वाहन प्रदूषणस्य प्रभावि नियन्त्रणं सुनिश्चेतुं दिल्ली सर्वकारेण एषः निर्णयः कृतः। नूतन निर्देशानुसारं वैध नियन्त्रणाधीन प्रदूषण प्रमाणपत्र सहितानि वाहनानि विशेषतया ईन्धनस्य आपूर्तिं कारयितुं शक्नुवन्ति। सर्वकारेण उक्तं यत् कार्यान्वयने शून्य सहिष्णुतां सुनिश्चित्य सर्वेषु सम्बन्धित संस्थासु उत्तरदायित्वं स्पष्टतया निर्धारितं वर्तते। सर्वकारेण ह्यः ऑनलाइन गेमिंग नियमानां प्रचारं नियमनं च 20-26 इत्यस्य सूचना प्रदत्ता, यद्धि आगामि मासस्य प्रथमदिनात् आरभ्य प्रवर्तमानं भविष्यति। नियमानाम् उद्देश्यम् ऑनलाइन क्रीडायाः नियमनं, नागरिकाणां रक्षणं, वित्तीय व्यवस्थायाः रक्षणं, समन्वित प्रवर्तनस्य सक्षमः उपयोक्तृ अधिकारस्य समर्थनं च वर्तते। जोहान्सबर्ग इत्यत्र तृतीय महिला T20 अन्ताराष्ट्रिय क्रिकेट क्रीडायां गतरात्रौ दक्षिणाफ्रिका महिलादलेन भारतीय महिलादलं 9 स्तोभकैः पराजितम्। IPL क्रिकेट क्रीडायां गतरात्रौ राजस्थान रॉयल्स दलेन लखनऊ सुपर जायंट्स दलं 40 धावनाङ्कैः पराजितम्। रवीन्द्र जडेजा क्रीडाश्रेष्ठ पुरस्कारेण सभाजितः। अद्य सायं 7:30 मुम्बई इंडियन्स दलं चेन्नई सुपर किंग्स दलं विरुध्य क्रीडिष्यति। इति वार्ताः।